यदि रामा यदि च रमा यदि तनयो विनयगुणोपेतः तनये तनयोत्पत्तिः सुरवरनगरे किमाधिक्यम्। नमो नमः प्रियाः श्रोतारः, संस्कृतसाप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां सर्वेषां हार्दिकं स्वागतम् अभिनन्दनं च। अहं ऋचा झा कार्यक्रमस्य उद्घोषिका उपस्थितास्मि नूतनम् अङ्कम् आदाय। अयि संस्कृतसेवारताः श्रोतारः, आगच्छन्तु सर्वप्रथमं शृण्मः अस्माकं सहयोगिना डॉक्टर रूपलाल द्वारा प्रस्तुतम् अद्यतनं सुभाषितम्। इह लोकेऽपि धनिनां परोऽपि स्वजनायते स्वजनोऽपि दरिद्राणां तत्क्षणात् दुर्जनायते। अर्थात इस संसार में धनवान व्यक्ति से अपरिचित लोग भी अच्छे संबंधियों की तरह अर्थात सगे संबंधियों की तरह सद्व्यवहार करते हैं, परंतु दरिद्र अर्थात निर्धन व्यक्ति से तो उसके अपने संबंधी भी नीच व्यक्तियों जैसा कुव्यवहार करते हैं। अहो सत्यम, किंतु अतितृष्णा न कर्तव्या, तृष्णां न परित्यजेत्, शनैः शनैश्च भोक्तव्यं स्वयं वित्तम् उपार्जितम्। प्रियमित्राणि, अग्रेसरामः सम्प्रति प्रसङ्गप्रभागं प्रति, यत्र सुमधुरस्वरेण हरिशरणाष्टकम् इति स्तोत्रं प्रस्तौति अस्मदीयः सहयोगी नरेन्द्र दत्त सेमवालः। ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो। तस्मात् त्वमेव शरणं मम दीनबन्धो। 「
संस्कृत समुपासकाः प्रियाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विक वृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी सुषमा शर्मा। प्रशासनस्य निर्धन कल्याण योजनाभिः देशे क्रान्तिः सम्भाव्यते इति प्रतिपादितं प्रधानमन्त्रिणा नरेन्द्र मोदिना। रक्षामन्त्रिणा नवदिल्ल्यां शंघाई सहयोग संघटनस्य सदस्यदेशानां रक्षामन्त्रिभिः साकं द्विपक्षीय वार्ता विहितास्ति। कर्णाटक राज्ये प्रधानमन्त्रिणा दृश्य श्रव्य छायांकन माध्यमेन 50 लक्षोत्तर दलीय कार्यकर्तारः सम्बोधिताः। प्रोक्तं च यत् विजय प्रयासः एव दलाय विजयम् अवाप्स्यति। उत्तराखण्डे श्री बद्रीनाथ मन्दिरस्य द्वारम् उद्घाटितम्। अवसरेऽस्मिन् मन्दिरं पुष्पैः सुसज्जितः। वैदिक मन्त्रोच्चारैः सह द्वाराणि समुद्घाटितानि। कावेरी अभियानान्तर्गतं संघर्षग्रस्त सूडान देशात् शतोत्तर 11 भारतीय नागरिकाः सुरक्षितरीत्या निष्कासिताः। सम्मान्याः श्रोतारः, साप्ताहिकी वार्तानन्तरं पुनः उपस्थिताहं ज्ञान विज्ञान प्रभागान्तर्गतम् एकं साक्षात्कारम् आदाय। अस्माभिः साकं संवादाय उपस्थितोऽस्ति अस्माकं सहयोगिना सुनील जोशिना सह काशी हिन्दू विश्वविद्यालयस्य व्याकरण विभागस्य प्रोफेसर रमाकान्त पाण्डेय वर्यः। अद्य अस्माभिः सह आकाशवाण्यां संवादार्थं समुपस्थिताः सन्ति सुख्याताः वाराणस्याः वैयाकरणाः प्रोफेसर रमाकान्त पाण्डेयवर्याः। सादरं प्रणमाञ्जलिः निवेद्यते, सुस्वागतं च क्रियते भवताम्। आचार्याः, काशी किमर्थं सकलविद्यायाः राजधानी उच्यते, तत्रादौ विज्ञापयन्तु भवन्तः। अद्य अहम् आकाशवाण्यां सेवायै संवादम् उपस्थापयितुं च अहम् अत्र उपस्थितोऽस्मि। सर्वप्रथमं भवतां समुपस्थितानां सर्वेषां विदुषाम् अहं हृदयेन स्वागतं व्याहरामि। अतः परं काश्यां व्याकरणशास्त्रस्य कीदृशाः विद्वांसः अभूवन्, तेषां व्याकरणशास्त्रविषये गभीरा च कीदृशी शैली आसीत्, बृहत्तमा परम्परा काश्यां व्याकरणस्य आसीत् इत्यस्मिन् विषये अहं किञ्चित् उपस्थापयितुम् उपक्रमे। काश्यां व्याकरणस्य गभीरा परम्परा आसीत्। तस्यां परम्परायां नैके विद्वांसः, नैके चिन्तकाः, मनीषिणः व्याकरणशास्त्रस्य अभूवन्। तेषु सर्वेषु विद्वत्सु पण्डितप्रवराः रामप्रसाद त्रिपाठिवर्याः, पाणिनि शब्देन अलङ्कृताः अभिनव पाणिनिसदृशाः विद्वांसः अभूवन्। शताधिकाः छात्राः तेषां सन्निधौ अध्ययनं कृतवन्तः। अतः परम् अस्माकं विद्यागुरवः पण्डितप्रवराः पण्डितश्री राममनोहर मिश्रमहाभागाः व्याकरणशास्त्रस्य विशिष्टाः विद्वांसः अभूवन्। तेषामपि शैली परिष्कृता आसीत्। परम्परायाः संरक्षणाय ते कटिबद्धाः आसन्। एवं रीत्या बहवः विद्वांसः शास्त्रसंरक्षणाय कटिबद्धाः सङ्कल्पिताश्च आसन्। साम्प्रतं व्याकरणस्य परम्परा न तादृशी विद्यते यादृशी पुरा आसीत्। तथापि अहम् एकाकी काश्याम् अहर्निशं प्रयते यादृशं व्याकरणशास्त्रं प्राक्पुरा आसीत् तादृशम् एव व्याकरणशास्त्रं पुनः अत्र स्यात्। व्याकरणस्य यौवनं काश्यां सदैव स्यात्, तदर्थमहम् अनुदिनं प्रयते। आचार्याः, काश्यां कीदृशी व्याकरणपरम्परा पुराकालात् साम्प्रतम् अपि दृश्यते? नूतन शिक्षा पद्धतौ पारंपरिक शास्त्राणाम् अपि स्थानं विद्यते। मान्यमान्याः अस्माकं परमयशस्काः भारतदेशस्य अत्यन्तं प्रसिद्धजनाश्च प्रधानमन्त्रिणः नरेन्द्र मोदी महाभागाः विद्यन्ते। येषां सविधौ, येषां सन्निधाने, येषां नेतृत्वे नूतन शिक्षा पद्धतेः निर्माणम् अभूत्। तस्यां पद्धतौ नैके प्रयासाः कृताः विद्यन्ते। छात्राणां सारल्यमपि विद्यते। अनेके छात्राः सरलतया शास्त्रस्य अध्ययनं कुर्युः। एतस्मिन् विषये सर्वकारस्य महान् प्रयासो विद्यते। अहं नूतनशिक्षायाम् एवं चिन्तयामि यत् परम्परायाः पारम्परिकशास्त्राणां च एकं विशिष्टं महत्त्वपूर्णं तस्यां शिक्षापद्धतौ स्थानं स्यात्।
इति अहं वारं कामये। आचार्याः नूतन शिक्षा नीतौ कथं संस्कृतस्य परिरक्षणाय सविशेषा व्यवस्था कृता वर्तते। अस्याः कृते भवतां विभागे का शिक्षण पद्धतिः आविष्कृतास्ति। संस्कृतस्य समुन्नतिः कथं स्यात् एतस्मिन् विषयेपि मदीयं चिन्तनं भिन्नं विद्यते। अहम् एवं वारं कथयामि। विदुषां सभामध्येपि अहम् एवं ब्रवीमि यत् अस्माकं जीवने बहूनि कार्याणि सन्ति, किन्तु भगवता विश्वनाथेन यद् दायित्वम् अस्मभ्यं सर्वेभ्यः विद्वद्भ्यः दत्तं, तस्य दत्तस्यास्य दायित्वस्य सम्पूर्तिः यदि अस्माभिः क्रियते तदा अवश्यं परम्परायाः उन्नतिः भविष्यति, संस्कृतस्य उन्नतिः भविष्यति। एवं द्वितीयं तथ्यम् इदानीं प्रकटयामि। विद्वांसः बहवः भवन्ति, शास्त्रज्ञाः बहवः भवन्ति, किन्तु यदि विदुषां जीवने आचार्यविचारः समीचीनः नास्ति, संस्कारः समीचीनः नास्ति, तादृशी साधना यदि नास्ति, तदा संस्कृतशास्त्रेषु तेषां प्रभावः न तथाविधः दरीदृश्यते, न छात्रेषु तेषां प्रभावः। अतः परम्परायाः उन्नतिः, संस्कृतशास्त्राणां च समुन्नतिः, पारम्परिकशास्त्राणां संरक्षणं तदैव भविष्यति यदि विद्वांसः आचरणसम्पन्नाः भवेयुः इत्येव उक्त्वा अहं विरमामि। आचार्याः भवद्भिः संस्कृतस्य उन्नत्यै स्वकीयं विशिष्टं योगदानम् अस्ति प्रदत्तम्, यद्धि निश्चयेन अस्माकं कृते वर्तते पथप्रदर्शकम्। आकाशवाणी पक्षतः अस्य संवादस्य कृते भवद्भ्यः धन्यवादाः। नमो नमस्ते। एतस्याम् आकाशवाण्यां नैकविध प्रश्नान् गृहीत्वा अहम् अत्र स्वकीयं चिन्तनं प्रस्तुतवान्। आकाशवाणी पक्षतः मह्यं तेभ्यः अन्येभ्यश्च समयम् आकाशवाणी दत्तवती। अतः तस्यां संस्थायां ये सन्ति कार्यकुर्वाणाः तेभ्यः सर्वेभ्यः अहं धन्यवादं प्रेक्षामि। आकाशवाणी माध्यमेन परम्परायाः संरक्षणं तैः सर्वैः कार्यं कुर्वद्भिः क्रियते इति अस्माकं सर्वेषां सौभाग्यम्। अहम् अस्मिन् सन्दर्भे कार्यं कुर्वद्भ्यः सर्वेभ्यः, भागं गृहीतवद्भ्यः, श्रोतृभ्यः, अन्येभ्यश्च विद्वद्भ्यः सर्वेभ्यः अहं धन्यवादं प्रयच्छामि। धन्यवादाः। मन्येऽहं यत् अनेन संवादेन भवन्तः सर्वे निश्चयमेव लाभान्वितं भविष्यन्ति। अयि संस्कृतसमाराधकाः, अद्य बालवल्लरी प्रभागे डॉक्टर साधना शर्मणा प्रस्तूयते एका रुचिकरा कथा। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति सर्वं हि मूर्खमण्डलम्। कस्मिंश्चित् वने कश्चन वृक्षः आसीत्। तत्र सिन्धुकः नाम विचित्रः पक्षी वसति स्म। तस्मिन् विचित्रता इयमासीत् यत् तस्य पुरीशे स्वर्णम् उत्पद्यते स्म। एकदा कश्चन व्याधः तत्र वनं गतवान्। तदा सः पक्षी तस्य पुरतः एव पुरीशोत्सर्जनं कृतवान्। पुरीशे स्वर्णं दृष्ट्वा व्याधः आश्चर्यः अभवत्। सः चिन्तितवान्, पर्यन्तं मया एतादृशः पक्षी न कदापि दृष्टः। अहो, एतस्य पुरीशे स्वर्णमुत्पद्यते। सः जालं प्रसार्य पक्षिणं गृहीतवान्, पञ्जरे च स्थापितवान्। एतेन पक्षिणा अहं किं करिष्यामि? ईदृशः विचित्रः पक्षी महाराजस्य समीपे एव भवेत्, अतः महाराजाय एव पक्षिणं प्रदास्यामि। चिन्तयित्वा सः नगरं गतवान्। महाराजं दृष्ट्वा उक्तवान्, महाराज, एषः कश्चन विचित्रः पक्षी, अस्य पुरीशे स्वर्णमुत्पद्यते। महाराजः अतीव सन्तुष्टः जातः। सः सेवकान् उक्तवान्, भो सेवकाः, एतं पक्षिणं रक्षन्तु, व्याधाय प्रभूतं पारितोषकं यच्छन्तु। तदा मन्त्री महाराजम् उक्तवान्, महाराज, एषः व्याधः असत्यं वदति। कदाचित् वा पक्षीपुरीशे स्वर्णम् उत्पद्यते किम्? एतत् असत्यमेव। व्याधस्य वचने विश्वासः न करणीयः। पक्षिणं पञ्जरतः विमोचयन्तु। सेवकाः मन्त्रीवचनानुसारं पञ्जरद्वारम् उद्घाटितवन्तः।
पक्षी पञ्जरतः उड्डीय राजभवनस्य उन्नतेद्वारे उपविष्टवान्। तत्र तेन पुरीषोत्सर्जनं कृतम्। तदा पक्षी चिन्तयति, पूर्वं तावत् अहं मूर्खः, द्वितीयः पाशबन्धकः, ततो राजा च मन्त्री च, सर्वं हि मूर्खमण्डलम्। अहो मनोरञ्जनी एषा कथा। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः श्रावयति त्रिवार्णिकध्वजमालक्ष्य संस्कृत हिन्दी उड़िया भाषासु कतिचन वाक्यानि। प्रथमं वाक्यमस्ति अस्माकं राष्ट्रिय ध्वजे त्रिवर्णाः विद्यन्ते। पहला वाक्य है हमारे राष्ट्रीय ध्वज में 3 रंग है। उड़िया में आम जातीय पताकारे तीनोटी रंग अछि। द्वितीयं वाक्यमस्ति सर्वोपरि केसर वर्णः शौर्यस्य त्यागस्य च सूचको वर्तते। दूसरा वाक्य है सबसे ऊपर केसरिया रंग शौर्य एवं त्याग का सूचक है। उड़िया में सबुठारु ऊपररे केसर रंग शौर्य एवं त्यागर सूचक अटे। तृतीयं वाक्यमस्ति मध्ये श्वेतवर्णः सात्विकतायाः शुचितायाः प्रतीकस्वरूपः। तीसरा वाक्य है मध्य में सफेद रंग है जो सात्विकता और पवित्रता का प्रतीक है। उड़िया में मध्यरे धला रंग अछि याः सात्विकता ओ पवित्रतार प्रतीक अटे। चतुर्थं वाक्यमस्ति अधस्ततात् हरितवर्णः सुषमायाः उर्वरतायाश्च द्योतको वर्तते। चौथा वाक्य है सबसे नीचे हरा रंग है जो हरियाली एवं उर्वरता का द्योतक है। उड़िया में सबुठारु तलरे थिबा सबुज रंग याः सूक्ष्मा ओ उर्वरतार सूचक अटे। पंचमं वाक्यमस्ति ध्वजस्य मध्ये चक्रम प्रगतेः प्रतीकमस्ति। पांचवा वाक्य है झंडे के मध्य में विद्यमान चक्र प्रगति का प्रतीक है। उड़िया में पताकार मध्यरे देखाया उथिवा चक्रटी प्रगतिर प्रतीक अटे। धन्यवादाः। संस्कृत हिन्दी भाषाभ्यां सह उड़िया भाषायाः अयं संगमः स्यात् नूनम् आह्लादकरः ज्ञानवर्धकश्च। प्रियमित्राणि, यथा भवन्तः जानन्ति यत् कार्यक्रमेऽस्मिन् वयम् एकस्य पुस्तकस्य समीक्षामपि कुर्मः। तस्मिन्नेव प्रसंगे सरदार पटेल इत्यनेन सह सम्बद्धस्य पुस्तकस्य संक्षिप्ततमां समीक्षां प्रस्तुतं करोमि। भारतदेशस्य स्वातन्त्र्य प्राप्त्यर्थं ये वीराः प्राणार्पणं कृतवन्तः तेषु सरदार वल्लभभाई झवेरभाई पटेलस्य स्थानं प्रमुखमस्ति। सः न केवलं स्वतन्त्रता प्राप्त्यर्थं संलग्नः आसीत्, अपितु देशस्य राज्यानि एकीकृत्य स्वातन्त्र्यमपि सुदृढं कृतवान्। मनसि गर्वम् उपजायते यत् एतादृशः वीरः अस्माकं देशे जन्म अलभत्। यथार्थेन पश्यामश्चेत् कस्यचिदपि देशस्य इतिहासः एतादृशैः विभूतिभिः सञ्जीवितो भवति। भारत प्रशासनस्य सूचना प्रसारण मन्त्रालयस्य प्रकाशन विभागेन प्रकाशितस्य अस्य पुस्तकस्य लेखन समये सामग्रीणां प्रामाणिकता किमपि समाह्वानं स्यात्। त्रिपुरारी ठाकुरेण अनुदिते पुस्तकेऽस्मिन् भारतस्य महत्वयुतानि चरित्राणि कथेति चित्रमाध्यमेन प्रदर्शितानि सन्ति, यत्र सरदार पटेलस्य जन्मतः मृत्युपर्यन्तं कृतस्य स्वातन्त्र्य संघर्षस्य विषये सुस्पष्टतया वर्णनमस्ति। आशासे सुदयः श्रोतारः पुस्तकमिमं समन्विष्य द्रक्ष्यन्ति पठिष्यन्ति च। सहृदयाः श्रोतारः संस्कृत साप्ताहिकी इति कार्यक्रमविषये भवन्तः स्वकीयान् विचारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् अन्तर्जालीय सम्पर्कसूत्रमस्ति sanskritasaptahiki@gmail.com। अयि श्रोतृजनाः, अधुना तु कालः समायातः प्रस्थानवेलायाः। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामः। भवेत् तावत् मङ्गलम्।